गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः। सूर्यस्पत्तिकिरीटमुत्पतिलक प्रोद्भासि बालान्तरं कारुण्याकुलनेत्रम् आत्रहसितोल्लासं सुनासापुटं घण्डोत्यन्मकरापकुण्डलयुगं घण्डोज्ज्वलत्कौस्तुभं तद्रूपं पणमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्गतकङ्कणोत्तममहा रत्नाङ्गुलीयाङ्गित श्रीमद्बाहुसदुष्कसङ्गतकदा शङ्कारिभङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपतां मूर्तिं तवार्तिचितम्। यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं मुष्णादि विष्णो विभो। तत्तातृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्त्वेष्वपि तेनास्या पदकष्टमच्युत विभो त्वद्रूपमाणोज्ञय प्रेमस्थैर्यमयात् चापलपलात् चापल्यवार्तोदभूत्। लक्ष्मीस्तावकरामणीयककृतैवेयं परेष्वस्थिरेति अस्मिन् अन्यदभिप्रमाणमधुना पश्यामि लक्ष्मीपते। येत्पद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः देष्वेषा वसति स्थिरैव दयित प्रस्तावदत्तादरा। एवं भूतमनोज्ञदानवसुता निष्यन्तसन्तोहणं त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वतां सत्यः प्रेरयते मतिं मतयते रोमाञ्जयत्यङ्ककं व्यासिन् सत्यपि शीतबाष्पविसरैः आनन्दमूर्चोद्भवैः। एवं भूतदया हि भक्त्यभिहितो योगस्य योगत्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैः लभ्या रमावल्लभ। निष्कामं नियतस्त्वधर्मचरणं यत्कर्म योगाभितं तत्तूरेत्यफलं यदौपनिषत् ज्ञानोपलभ्यं पुनः तत्तु व्यक्तदया सुदुर्गमसुदर्गमधरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराणि कर्मपटलानि आश्चर्यनिर्यन्मलाः बोधे भक्तिपदे तवाप्युचितता आयान्ति किं तावता। क्लिष्ट्वा दर्कपते परं तव ब्रह्माख्यमन्ये पुनः चिद्दात्रत्वं कृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कदा रसामृतचरी निर्मज्ञनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् आलेशतस्तन्वती। सत्यसिद्धिकरी जयत्ययि विभो सैवास्तु मेत्वत्पथ प्रेमप्रौढिरसात्रदातृदरं वातालयाधीश्वर। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः।